मन्ये वरुणशङ्कया। सायङ्कालः 7:00 आसीत्। दूरचित्रवाण्यां कौटुम्बिका मालिका प्रावर्तत। खलनायिकां दूषणानि दत्वा माता मालिकां पश्यन्ती आसीत्। दूरनियन्त्रकः तस्याः एव हस्ते आसीत्। तातः तस्याः समीपे पर्यङ्के उपविष्टवान्। मम सहोदरी सुरुचि चलभाषे वाट्साप् विभागे सल्लपन्ती आसीत्। तदा उत्पीठिकायां दूरभाषः वादितः। बालिकामग्नया मात्रा दूरभाषध्वनिः नैव श्रुतः। दूरभाषे मम पितुलः आसीत्। तातेन सह वार्तालापः आरभत। बन्धो, तव चलभाषे सैलेण्ट् मोड् अस्ति वा? 2 वारं सम्पर्कः कृतः मया। दूरभाषया अपि सम्पर्कः कृतः। न दूरचित्रवाण्यां मालिका प्रवर्तते। तातः अवदत्। अवगतम्। अत्रापि तथैव दृश्यम्। अतः सौधायाम् आगत्य वदामि। अस्तु, इदानीं दूरचित्रवाण्याः ध्वनिं न्यूनं कृत्वा दूरभाषस्य ध्वनिं वर्धयतु। मया किञ्चित् वक्तव्यं। सर्वान् आह्वयतु। पितुलः कथितवान्। आम्, आगताः सर्वे। अधुना वद। श्वः रविवासरः अस्ति। कोऽपि विशेषः कार्यक्रमः नास्ति वा? अस्ति चेत् मा कुरु। वयं सर्वे एकदिवसीययात्रां गच्छामः। सः अवदत्। किन्तु कुत्र गच्छामः? कति वादने? कदा प्रत्यागच्छामः? श्वः वयम् उषसि 6:30 प्रतिष्ठामहे। वहिनीं कथय, किमपि पाथेयपात्रं मा गृहाण। इच्छसि चेत् पृथुकान् जलकूपीं च गृहाण। वयं प्रभाते चतुश्चक्रिकया प्रतिष्ठामहे। रे मुकुन्द, प्रथमं सम्यक् व्यवस्थापनं कुरु, सर्वान् पृच्छ। तातः अवदत्। अहं तु आगच्छामि। प्रवासे मया सह शर्मिष्ठा अपि अस्ति। आवां रुपित्रं गृह्णीवः इति सुरुचिवत्। अथ किम्, अहमपि श्वः चतुश्चक्रिकां चालयामि। माता सोत्साहमुक्तवती। किन्तु अहं युष्माभिः सह न आगच्छामि। अद्य मम नैट् शिफ्ट् वर्तते। आरात्रि सङ्गणके कार्यं करोमि। श्वः आदिवसं निद्रामि। अहमुक्तवान्। दूरभाषे बहुकालपर्यन्तं सम्भाषणं भूतं। तदनन्तरं निश्चितं। ते सर्वे श्वः एकदिवसीययात्रां गमिष्यन्ति। पितुलस्य एकदिवसीययात्रायोजना सर्वेभ्यः अरोचत। तथापि त्वया विना यात्रां कथं गच्छामः इति पितरौ सुरुचि च सखेदम् अवदताम्। येन केन प्रकारेण 7 जनानाम् एकदिवसीययात्रा दृढीभूता। तदनन्तरं ते भोजनं कृत्वा अशेरत। अहं कक्षे सङ्गणके निजकार्यम् आरब्धवान्। अन्येद्युः पादोन 7:00 ते सिद्धीभूताः। माता एकं पृथुकभरितं पाथेयपात्रं तथा च जलकूपीं गृहीतवती। याने केवलं वार्तालापः न भवति, अपि तु ऊर्जायै खादनं भवति। पितुलः नैव आगतवान्। ह्यः सः 6:30 प्रतिष्ठामहे इति उक्तवान्, किन्तु स्वयमेव विलम्बं कृतवान्। अहं तु तेषां गमनस्य प्रतीक्षां कृतवान्। अद्य आदिवसं मम एव राज्यं। यथेच्छं खादामि, यथेच्छं दीर्घकालं निद्रामि। न कस्यापि विरोधः। अहं शनैः पर्यङ्के सुप्तवान्, किन्तु सुरुचि पुनः माम् उत्थापितवती। अस्मासु गतेषु द्वारं पिधाय स्वपिः। इदानीम् उत्तिष्ठ। 7:00 अस्माकं गेहस्य पुरतः पितुलस्य चतुश्चक्रिका आगच्छत्। तदा ते सर्वे यात्रायै प्रस्थितवन्तः। अधुना अहं गृहे एकाकिनः एव आसम्। आरात्रि सङ्गणके कार्यं भूतं। विश्रामार्थं निद्रा आवश्यका। अहं द्वारं पिधाय शयनकक्षे आगतवान्। तदा एव द्वारघण्टा वादिता। एते किमर्थं प्रत्यागताः? किमपि विस्मृतं वा इति विचिन्त्य अहं द्वारम् उद्घाटितवान्। द्वारे दुग्धपालः आसीत्। महानसात् पात्रम् आनयित्वा तं दत्तवान्।
तत्र एव नेत्रे निमील्य स्थितवान्। उत्तिष्ठतु महोदय, दुग्धं गृह्णातु, सः अवदत्। अहं तद् दुग्धभरितं पात्रं शीतकपाटे आधत्तवान्। पुनः पर्यङ्के सुप्तवान्। नेत्रे निद्रया निमीलिते तदा एव चलभाषः वादितः। चलभाषे सुरुच्याः वाय्स् मेसेज् आसीत्। वयं प्रस्थितवन्तः रात्रौ एव प्रत्यागमिष्यामः। तावत्पर्यन्तं सुखेनैव स्वपिहि। मध्ये उत्थाय माध्याह्नभोजनं कुरु। दुग्धं गृहाण। तथैव शीतकपाटे न आधत। तत् तापयित्वा एव स्वपिहि, न चेत् दुग्धं नश्यति। हन्त। आम् इति रिप्लै लिखित्वा अहम् उत्थितवान्। निद्रा विचलिता एव, अतः महानसं गत्वा निर्दिष्टं कार्यम् अहं पूरयितवान्। 8:30 समयः आसीत्। शयनकक्षे पुनः निद्राराधनम् आरब्धः। अहम् अस्फुटतया कलाकद्वयपर्यन्तं सूक्तवान्। 10:30 पुनः द्वारघण्टा वादिता। अधुना अहं सकोपं द्वारम् उद्घाटितवान्। मत्पुरतः अस्माकं प्रतिवेशिनी साने महोदया आसीत्। आलोक, तव मात्रा सह वार्तालापभूतः। ते सर्वे पर्यटनार्थं गताः किल? आम्, प्रभाते गताः। सा उक्तवती तव कार्यम् आसीत्, अतः त्वं न गतवान्। किन्तु अहमपि उक्तवती, चिन्ता मास्तु, सानन्दं पर्यटतु। अद्य आलोकः अस्माकं गृहे भोजनाय आगच्छति। धन्यवादाः महोदये, किन्तु इदानीं न आगन्तुं शक्नोमि। इदानीं निद्रायाः आवश्यकता, न तु भोजनस्य। अहं प्रयत्नपूर्वकं कोपं नियन्त्र्य सविनयम् उक्तवान्। त्वं सुप्तवान् असि किल? क्षमस्व क्षमस्व। अस्तु, अहमेव तां भोजनपेटिकां ददामि। यदा उत्तिष्ठसि तदा भोजनं कुरु। द्वारम् उद्घाटितं स्यात्, अचिरात् एव आगच्छामि। साने महोदयायाः प्रतिवेशिधर्मः मत्कृते मस्तकशूलः भूतः। द्वारम् उद्घाट्य अहं तत्र एव स्थितवान्। क्षणद्वयोत्तरं साने महोदया आगतवती। तया दत्तां भोजनपेटिकां गृहीत्वा द्वारं पिधाय अहम् अन्ते आगतवान्। चलभाषे सुरुच्याः सन्देशः आसीत्। साने महोदया भोजनं दत्तवती। एन्जाय् कुरु। कारवेल्लशाकं, रोटिकाः, दध्योदनम्, आहाहाहा। एनं सन्देशं पठित्वा तस्यै कुपितवान् अहम्। स्वयं तु उपाहारगृहे विविधान् खाद्यपदार्थान् खादति, अत्र मां सन्देशं करोति, कारवेल्लशाकं खाद। तां भोजनपेटिकां न उद्घाट्य अपि भोजनं कथमस्ति इति सम्यक् अवगतं मया। एतस्मात् शाकात् तु प्रभाते पक्वं शाकं स्वादुतरम्। अहं वातायनानि अपि पिधाय शयनकक्षे आगतवान्। 11 समयः। किञ्चित् बुभुक्षा जाता अधुना, अतः स्नात्वा भोजनाय उपविष्टवान्। माता मत्कृते रोटिकाः तथा च आलुकशाकं सिद्धं कृतवती। तत्सहितं साने महोदया अपि पेटिकां दत्तवती। पेटिकायां 3 रोटिकाः, कारवेल्लशाकं, दध्योदनम् एते पदार्थाः आसन्, किन्तु सर्वे पदार्थाः शीताः। अहं तद् भोजनं वायुचुल्याम् उष्णीकृत्वा खादितवान्। आलस्यं वारयित्वा भोजनस्थालिकाम् एवं पात्राणि क्षालयितवान्। अधुना तु द्वारं नैव च उद्घाटयामि इति विचिन्त्य पर्यङ्के सुप्तवान्। कलाकोत्तरं पुनः द्वारघण्टा वादिता। प्रथमं दुर्लक्ष्यं कृतवान्, किन्तु कोऽपि मम निद्रायाः शत्रुः द्वारे प्रतीक्षां कृतवान्। अहं सकोपं द्वारम् उद्घाटितवान्। बहिः एकः मनुष्यः स्थितः। सुदिनं महोदय, मम नाम वरुणः। भवतः समयः अस्ति चेत् मया किञ्चित् वक्तव्यं, सः उक्तवान्। न समयः नास्ति, क्षम्यताम् इत्युक्त्वा अहं द्वारं पिधत्तवान्। पुनः सः मनुजः माम् आहूतवान्। अहम् अगतिकतया द्वारं पुनः उद्घाटितवान्। महोदय, कृपया गच्छतु, अहं बहु श्रान्तः अधुना। महोदय, भवतः श्रान्तिं निवारयितुम् एकः शोभनः उपायः अस्ति
उपविशामि वा? धन्यवादः। महोदय, श्रान्तिं निवारयितुम् इदं तैलं बहु उत्तमं। भवान् एकवारं तैलसमुक्षणं करोति चेत् इयती उत्तमा निद्रा भवति, इयती उत्तमा निद्रा भवति। सर्वे भवन्तः कुम्भकर्णः इति मन्यन्ते। उत्तमनिद्रायै मां तैलस्य आवश्यकता नास्ति। भवतः भाषणं समाप्तं चेत् कृपया गच्छतु। आम् आम्, गच्छामि। जनानां मनःशान्ति इति अस्माकं ब्रीदम्। भवान् एव कथयतु, केवलम् उत्तमं शयनं पर्याप्तं वा? शयनोत्तरम् अलसनिवारणम् आवश्यकम्। अलसः हानिकारकः। भवता श्रुतं वा? अलसस्य कुतो विद्या, अविद्यस्य कुतो धनम्, अधनस्य अस्तु अस्तु अस्तु, अग्रे वदतु। तदर्थम् इदम् अनालसफेनकम्। भवान् अनेन फेनकेन स्नाति चेत् शतगुणितेन उत्साहेन अवशिष्टानि कार्याणि करोति। विश्वसतु मयि। मह्यं स्नानमेव न रोचते, अतः इदं फेनकं मत्कृते व्यर्थम्। इदानीं भवान्? गच्छामि महोदय, निश्चयेन गच्छामि। तत्पूर्वं भवान् स्नानेन विना अपि प्रफुल्लितुम् इच्छति वा? इच्छति चेत् इदं सौरभकं भवत्कृते वरदानम् एव। इदं क्रीणामि चेत् भवान् गच्छति वा? नैव। मां यापयितुं भवान् क्रीणाति चेत् अहमपि न विक्रीणामि। भवान् जिघ्रतु, अनुभवतु, तदनन्तरम् एव क्रीणातु। यदि क्रेतुम् इच्छति चेत्? इच्छा नास्ति एव। अहं बहु श्रान्तः। इदानीं केवलं निद्रायाः आवश्यकता। भवान् कृपया गच्छतु। भवान् इच्छति चेत् फेनकं क्रीणामि। रिक्तहस्तं मा गच्छतु। यच्छतु, फेनकं यच्छतु। अहं कष्टेन उक्तवान्। महोदय, भवान् पुनः अनिच्छया क्रीणाति। मया पूर्वमेव कथितं, ग्राहकस्य मनःशान्ति इति भवतः ब्रीदं। जानामि, तथापि तत् फेनकं ददातु। फेनकं समाप्तमेव। यथा इच्छति भवान्। फेनकचतुष्टयस्य 99 रूप्यकाणि। अहं भवन्तं 100 रूप्यकाणि ददामि। बाढं। तं 100 रूप्यकाणि दत्वा अहं नतवान्। सः अगच्छत्। द्वारविक्रेतारः सुकुशलाः खलु? सः मया सह कलाकद्वयपर्यन्तम् आसीत्, किन्तु रिक्तहस्तं नैव गतवान्। तस्य संयमः, शान्तता, स्मितम्, एतान् गुणान् दृष्ट्वा अहं स्तिमितः। प्रभाते सपादसप्तवादनतः द्रातुं प्रयत्नशीलः आसम्, किन्तु अकस्मात् सर्वे जनाः मम निद्रायाः शत्रवः भूताः। प्रथमं दुग्धपालः, तदनन्तरं प्रतिवेशिनी, तदनन्तरं सुरुचि, इदानीम् एषः द्वारविक्रेता। एषः न आगच्छति चेत् सुखेनैव सुप्तः आसम्। मया एकः ख्यातः श्लोकः स्मृतः। कमले कमलाशेते, हरश्येते हिमालये, क्षीराब्धौ रमाकान्तश्येते, मन्ये मत्कुणशङ्कया। अस्मिन् श्लोके मत्कुणशङ्कया अस्य पदस्य परिवर्तनं मत्कृते वरुणशङ्कया इति स्यात्। यत्र एते देवताः शेरते तत्र निद्रां विचलितुं कोऽपि वरुणः न आगच्छति। एतादृशाः असुराः पृथिव्याम् एव वर्तन्ते। अत एव अहं प्रार्थनां करोमि, हे देवाः, अस्मासु प्रसीदन्तु। यथा भवन्तः भवदीयेषु स्थानेषु सुखेनैव शेरते, तथैव अस्मभ्यम् अपि निद्रासुखं यच्छन्तु। नास्ति शयनसमं सुखं, तत् सर्वे जनाः प्राप्नुवन्तु इति एव इच्छा।